ॐ ं श्रीदेव्यपरादक्षमापनस्तोत्ररत्नं न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं जानं तदपि च न जाने स्तुतिकदा न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने मातस्त्वदनुसरणं क्लेशहरणं विदेरज्ञानेन द्रविणा विरहेणालसतया विदेया चत्वा तव चरणयोर्या च्युतिरभूत् तदेतत् क्षन्तव्यम् जननि सकलोद्धारिणी शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयस्तव मया तदापि त्वं स्नेहं मयि निरुपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरलाः परं तेषां मध्ये विरलविरलोऽहं तव मदीयोऽयं त्याग समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति देवा विविधविधिसेवा कुलतया मया पञ्चासीते रदिकमपनीते तु वयसि తస్తవ యది కృపా నాపి నిరాలంబోలంబోదరా జననీకరణం స్వకోజల్ పాక మధుస్పాకోపమగిరా నిరాతకోరంకో విహరతి చిరంకోటికనకై तवा पर्णे कर्णे विशतिमनुवर्णे फलमिदं जनः को जानीते जननि जपनीयं जपविदौ चिताभस्मालेभो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपति कपालीभूते सो भजति जगदीशैकपदवीं भवानि त्वत्पानि ग्रहणपरिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भवति भवाञ्चापि च न मे न विज्ञानापेक्षास्यसि मुखी सुखे चापि न पुनः अतस्त्वां याचेऽहं जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपत न राधितासि विधिना किं रूक्षचिन्तनपरैर्न कृतं वचोभि स्यामे त्वमेव यदि किञ्चन मय्यनादे दस्ये कृपामुचितमम्ब परं तवैव आपः त्वदीयं करोमि दुर्गे करुणार्णवे शिवे वैतज्यत्वं मम भावयेदा क्षुदातृशाता जननीं स्मरन्ती जगदम्बविचित्रमत्र किं परिपूर्णा करुनास्ति चेन्मयि अपराधपरं परावृतं न हि माता समुपेक्षते सुतम् इति श्रीमच्छङ्कराचार्यविरचितं देव्यपराधस्तोत्ररत्नम्